अथ श्रीमदय्यप्पदीक्षितविरचितं महामहिमान्वितम् आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे పంచారణాభిత్రితయవతి నసన్నే తాకట్టులో ఉన్న బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. షట్కే నివిష్టః సప్తఛందస్తురంగహితవహనధురోహాయనాం శత్రివర్గ హ్యక్తాకప్తాఖిలాంగః స్ఫురతు మమ పురః స్యందనశ్చాందభానోః आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिव नभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्टम् तुहिनमहि जलान्यापिबन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्तिप्ररोहाः श्रेष्ठांस्तेषां सहस्रे त्रिदिववसुधयोः पञ्चदिग्व्याप्तिभाजां शुभ्रांशुं तारकौघं शशितनयमुखान् पञ्चचोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोऽन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथिज्ञानिनामुत्तरस्मिन् साक्षात् ब्रह्मेत्युपास्यं सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वः स्त्रीगन्धर्वयक्षा
मुनिवरभुजगा यातु धानाश्च नित्यम् नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुम् ब्रह्माण्डे यस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपं भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेशभावम् सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ओमित्युद्गीतभक्तेरवयवपदवीं प्राप्तवत्यर्क्षरेऽस्मिन् यस्योपास्तिः समस्तं दुरितमपनयत्वर्कबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रव्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषा दीप्यमानम् गायत्री मन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः साहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुःस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते संकीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयप्पदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्। अथ श्रीमदयप्पदीक्षितविरचितं महामहिमान्वितम् आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः
चक्रे पञ्चारनाभित्रितयवतिलसन्नेमि षट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरोहायनां क्षत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिव नभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्टं तुहिनमहि जलान्यापिबन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्तिप्ररोहाः श्रेष्ठां स्तेषां सहस्रे त्रिदिववसुधयोः पञ्चदिग्व्याप्तिभाजां शुभ्रां तारकौघं शशितनयमुखान् पञ्चचोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोऽन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथिज्ञानिनामुत्तरस्मिन् साक्षात् ब्रह्मेत्युपास्यं सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वः स्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातु धानाश्च नित्यं नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुं ब्रह्माण्डे यस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं
नित्यमादित्यरूपं भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेशभावं सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ओमित्युद्गीतभक्तेरवयवपदवीं प्राप्तवक्त्यक्षरेऽस्मिन् यस्योपास्तिः समस्तं दुरितमपनयत्वर्गबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रव्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषा दीप्यमानम् गायत्री मन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः साहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुःस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते संकीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयप्पदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्। अथ श्रीमदयप्पदीक्षितविरचितं महामहिमान्वितम् आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारणाभित्रितयवति लसन्नेमि षट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरोहायनां शत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिव नभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः
श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुप्ताः वर्षन्तस्तोयमुष्टं तुहिनमहि जलान्यापिबन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्ति प्ररोहाः श्रेष्ठां स्तेषां सहस्रे त्रिदिववसुधयोः पञ्चदिग्व्याप्तिभाजां शुभ्रां तारकौघं शशितनयमुखान् पञ्चचोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोऽन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथिज्ञानिनामुत्तरस्मिन् साक्षात् ब्रह्मेत्युपास्यं सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वः स्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातु धानाश्च नित्यं नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुं ब्रह्माण्डे यस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपम् भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेशभावं सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ओमित्युद्गीतभक्तेरवयवपदवीं
व्याप्तवक्त्यक्षरेऽस्मिन् यस्योपास्तिः समस्तं दुरितमपनयत्वर्कबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रव्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषा दीप्यमानम् गायत्री मन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः साहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुःस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते संकीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयप्पदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्। अथ श्रीमदयप्पदीक्षितविरचितं महामहिमान्वितम् आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारणाभित्रितयवति लसन्नेमि षट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरो हायनां शत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिव नभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुप्ताः वर्षन्तस्तोयमुष्टं तुहिनमहि जलान्यापिबन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्ति प्ररोहाः श्रेष्ठां स्तेषां सहस्रे त्रिदिववसुधयोः पञ्चदिग्व्याप्तिभाजां शुभ्रां तारकौघं
शशितनयमुखान् पञ्चचोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवति गुणसहस्रान्विता रश्मयोऽन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथिज्ञानिनामुत्तरस्मिन् साक्षात् ब्रह्मेत्युपास्यं सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वः स्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातु धानाश्च नित्यं नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालकिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुं ब्रह्माण्डे यस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपम् भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेशभावं सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ओमित्युद्गीतभक्तेरवयवपदवीं प्राप्तवक्त्यक्षरेऽस्मिन् यस्योपास्तिः समस्तं दुरितमपनयत्वर्गबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रव्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषा दीप्यमानम् गायत्री मन्त्रसेव्यं निखिलजनधियां प्रेरक
विनायकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि। अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः साहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुःस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते संकीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयप्पदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्।